ପ୍ରିୟ ଭକ୍ତଗଣ, ଆଜି ଦେବଦେବ ମହାଦେବଙ୍କ ପ୍ରିୟ ଶ୍ରାବଣ ମାସର ଦ୍ୱିତୀୟ ରବିବାର, ଆଉ ତା ସହିତ ମା ଲକ୍ଷ୍ମୀଙ୍କର ସବୁଠାରୁ ପ୍ରିୟ ତିଥି ଦଶମୀ ପରି ପବିତ୍ର ସଂଯୋଗ ମଧ୍ୟ। ପ୍ରିୟ ଭକ୍ତଗଣ, ଏପରି ମାନ୍ୟତା ଅଛି ଯେ ମାସମାନଙ୍କ ଭିତରୁ ଶ୍ରାବଣ ମାସଟି ହେଉଛି ସବୁଠାରୁ ପବିତ୍ର ଦିନ, କାହିଁକିନା ଏହି ମାସରେ ପ୍ରତ୍ୟେକ ଦେବୀ ଦେବତା ଏ ଧରାପୃଷ୍ଠ ଉପରେ ତାଙ୍କ କୃପାକୁ ପ୍ରଦାନ କରିଥାନ୍ତି। ତେଣୁ ଆଜି ପରି ପବିତ୍ର ମାସ ଓ ପବିତ୍ର ଦିନରେ ଆମେ ଆପଣମାନଙ୍କୁ ଭଗବାନ ସୂର୍ଯ୍ୟନାରାୟଣଙ୍କର ଏପରି ଏକ ଚମତ୍କାରୀ ମନ୍ତ୍ର ବିଷୟରେ କହିବା ପାଇଁ ଯାଉଛୁ, ଯେଉଁ ମନ୍ତ୍ରକୁ ଯଦି ଆପଣ କେବଳ 108 ବାର ଜପ ବା ଶ୍ରବଣ କରିଦିଅନ୍ତି, ତେବେ ବିଶ୍ୱାସ କରନ୍ତୁ ଭଗବାନ ସୂର୍ଯ୍ୟନାରାୟଣ ଆପଣଙ୍କ ରୋଗ ବ୍ୟାଧି ଓ କଷ୍ଟକୁ ତ ଦୂର କରିଥାନ୍ତି, ତା ସହିତ ଆପଣଙ୍କ ଜୀବନକୁ ଧନଧାନ୍ୟ ଓ ସମୃଦ୍ଧିରେ ମଧ୍ୟ ପରିପୂର୍ଣ୍ଣ କରିଦେଇଥାନ୍ତି। ପ୍ରିୟ ଭକ୍ତଗଣ, ଯଦି ଆପଣ ଆଜି କେବଳ ଏ ମନ୍ତ୍ରକୁ 108 ବାର ଜପ କରିଦିଅନ୍ତି, ନଚେତ୍ କେବଳ ଶୁଣି ମଧ୍ୟ ଦିଅନ୍ତି, ତେବେ ଆପଣଙ୍କ ଉପରେ ଭଗବାନ ସୂର୍ଯ୍ୟନାରାୟଣଙ୍କର ଆଶୀର୍ବାଦ ତ ରହିଥାଏ, ତା ସହିତ ମା ଲକ୍ଷ୍ମୀଙ୍କ କୃପାରୁ ଆପଣଙ୍କ ଜୀବନରେ ଥିବା ପ୍ରତ୍ୟେକ ଦରିଦ୍ରତା ଦୂର ହୋଇ ମା ଲକ୍ଷ୍ମୀ ଆପଣଙ୍କୁ ଅଥହ ଧନର ମାଲିକ ମଧ୍ୟ ବନେଇ ଦିଅନ୍ତି। ତେଣୁ ଯଦି ଆପଣ ଆପଣଙ୍କ ଜୀବନରେ ରୋଗ ବ୍ୟାଧି ବା ଦରିଦ୍ରତା କାରଣରୁ ଆପଣ ଅନେକ ଦୁଃଖ କଷ୍ଟରେ ଜୀବନ ବିତାଉଛନ୍ତି, ତେବେ ଆଉ ଡେରି ନକରି ଆଜି ପରି ପବିତ୍ର ଦିନରେ ଏ ମନ୍ତ୍ରକୁ ଆପଣ କେବଳ 108 ବାର ପର୍ଯ୍ୟନ୍ତ ଜପ କରିଦିଅନ୍ତୁ। ଆଉ ଯଦି କିଛି ବି କାରଣରୁ ଏ ମନ୍ତ୍ରକୁ ଜପ କରିବା ଆପଣଙ୍କ ପକ୍ଷରେ ସମ୍ଭବ ନ ହୁଏ, ତେବେ ଆପଣ କେବଳ ନିଜ ମୋବାଇଲକୁ ଚଲାଇ ଏ ମନ୍ତ୍ରକୁ ସମ୍ପୂର୍ଣ୍ଣ ଶ୍ରଦ୍ଧାର ସହିତ 108 ବାର ପର୍ଯ୍ୟନ୍ତ ଶୁଣି ନିଅନ୍ତୁ। ଦେଖିବେ ଆପଣଙ୍କ ଜୀବନରେ ଥିବା ପ୍ରତ୍ୟେକ ରୋଗ ବ୍ୟାଧି, ପ୍ରତ୍ୟେକ ସମସ୍ୟା ଓ ପ୍ରତ୍ୟେକ ଆର୍ଥିକ ସମସ୍ୟାକୁ ଭଗବାନ ସୂର୍ଯ୍ୟନାରାୟଣ ଓ ମା ଲକ୍ଷ୍ମୀ ସେହି କ୍ଷଣରୁ ହିଁ ଦୂର କରିବା ଆରମ୍ଭ କରିଦେବେ। ତେବେ ପ୍ରିୟ ଭକ୍ତଗଣ, ଆସନ୍ତୁ ଆପଣଙ୍କ ସମୟକୁ ଆଉ ଟିକେ ବି ନଷ୍ଟ ନ କରି ଭଗବାନ ସୂର୍ଯ୍ୟନାରାୟଣ ଓ ମା ଲକ୍ଷ୍ମୀଙ୍କର ଏହି ପବିତ୍ର ମନ୍ତ୍ରକୁ ସମ୍ପୂର୍ଣ୍ଣ 108 ବାର ପର୍ଯ୍ୟନ୍ତ ଶୁଣିନେବା। କିନ୍ତୁ ତା ପୂର୍ବରୁ ଯଦି ଆପଣ ଏପର୍ଯ୍ୟନ୍ତ ଏ ଭିଡ଼ିଓଟିକୁ ଗୋଟେ ଲାଇକ୍ ଟେ କରିନାହାନ୍ତି, ତେବେ ଜଲ୍ଦି ଏ ଭିଡ଼ିଓଟିକୁ ଗୋଟେ ଲାଇକ୍ କରିବା ସହିତ କମେଣ୍ଟରେ ଆପଣ ଜୟ ସୂର୍ଯ୍ୟନାରାୟଣ ନିଶ୍ଚୟ ଲେଖିଦିଅନ୍ତୁ, ଯାହାଦ୍ୱାରା ଭଗବାନ ସୂର୍ଯ୍ୟନାରାୟଣଙ୍କର କୃପା ଆପଣଙ୍କ ଉପରେ ସଦାସର୍ବଦା ପାଇଁ ରହିବ। ତେବେ ପ୍ରିୟ ଭକ୍ତଗଣ, ମନ୍ତ୍ରଟି ହେଉଛି ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ କୁରୁ କୁରୁ ସ୍ୱାହା। ହ୍ରିଂ ସୂର୍ୟାୟ ନମଃ, ଓମ୍ ଅର୍କାୟ ନମଃ, ଓମ୍ ନମୋ ଦିବାକରାୟ ଶାନ୍ତାୟ ମମ ଗୃହେ ଲକ୍ଷ୍ମୀଂ। कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा। ह्रीं सूर्याय नमः। ॐ अर्काय नमः। ॐ नमो दिवाकराय शान्ताय मम गृहे लक्ष्मीं कुरु कुरु स्वाहा।